अभिवादये अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। लोकसभायाम् अद्य उपस्थापितं स्यात् नेशनल स्पोर्ट्स गवर्नेंस इत्येतत् अथ एंटी डोपिंग संशोधनाख्यं विधेयकद्वयं। तत्रैव राज्यसभायां प्रस्तुतं स्यात् सामुद्रिक वाणिज्यिक संबद्धं महत्वपूर्णं विधेयकद्वयं। तावत् राज्यसभायाः बिजनेस एडवाइजरी कमिटी इत्येतस्यापि मन्त्रणा अद्यैव अस्ति नियता। अद्य ब्रिटेन मालदीव देशयोः यात्रां प्रति प्रस्थितः स्यात् प्रधानमन्त्री नरेन्द्र मोदी। ब्रिटेन देशेन समं द्विपक्षीय सम्बन्धगतानां व्यापकोपक्रमाणां भविष्यति समीक्षा। मालदीव देशस्य स्वतन्त्रतायाः वर्षपूर्ति समारोहे मुख्यातिथित्वेन उपस्थास्यति प्रधानमन्त्री मोदी। बांग्लादेशे जातायाः विमानदुर्घटनायाः अनन्तरं भारतेन सहयोगभावः प्रदर्शितः। प्रशासनेन तावत् व्रणितानां तत्कालोपचाराय बर्न स्पेशलिस्ट डॉक्टर इति विशेषज्ञाः चिकित्सकाः अथ परिचारिकाः प्रेषयिष्यन्ते ढाकानगरम्। श्रावणमासस्य पवित्रं शिवरात्रिदिनमुपलक्ष्य सज्जिताः शिवालयाः। बम बम भोले हर हर महादेव इत्युद्घोषैः गुञ्जितानि मन्दिराणि। निजयात्रायाः अन्तिमक्रमे गंगाजलं सम्प्राप्य भगवतः शिवस्य जलाभिषेकं कुर्वन्तः सन्ति श्रद्धालवः। अपि च क्रीडावार्तायाम् इंग्लैंड देशे अनुवर्तमानस्य T20 इत्येतस्य क्रिकेट द्वन्द्वस्य अनन्तरं भारतीय महिला क्रिकेट दलस्य एकदिवसीय क्रिकेट क्रीडा श्रृंखलायामपि जयः। तृतीये द्वन्द्वे 13 धावनाङ्कैः जयः समर्जितः। तावत् हरमनप्रीत इत्येतया खेलिता शतकीया पालिः। साम्प्रतं वार्ताः विस्तृतीकृताः। संसदः प्रावृट् सत्रस्य अद्य तृतीयं दिनम् अस्ति। तावत् लोकसभायां राज्यसभायाम् इत्येतयोः उभयोः सदनयोः अपि कार्यसूच्याम् अद्य विधेयकानि विचारार्थम् अभ्युपगमनार्थं च सूचीबद्धानि सन्ति। लोकसभायां केन्द्रीय खेलमन्त्री डॉक्टर मनसुख माण्डव्याः नेशनल स्पोर्ट्स गवर्नेंस इत्याख्यं विधेयकम् उपस्थापयेत्। एतस्य विधेयकस्य उद्देश्यं देशे खेलानां विकासः प्रोत्साहनं च अस्ति। सममेव डॉक्टर मनसुख माण्डव्याः ऐषमः राष्ट्रीय एंटी डोपिंग संशोधन विधेयकम् अपि लोकसभायाम् उपस्थापयेत्। एतस्य विधेयकस्य उद्देश्यं मादकपदार्थरोधिविधीनाम् अधिकप्रभावितया प्रवर्तनम् अस्ति। तत्रैव राज्यसभायाः वार्तां कुर्मः चेत् अद्य राज्यसभायामपि महत्वपूर्णं विधेयकद्वयं विचारार्थम् अभ्युपगमनार्थं च सूचीबद्धम् अस्ति। राज्यसभायां प्रस्तुतं सामुद्रिकवाणिज्यसम्बद्धं महत्वपूर्णं विधेयकद्वयं तत्र उपस्थापनार्थं नियतमस्ति। तावत् राज्यसभायाः बिजनेस एडवाइजरी कमिटी इत्येतस्य अपि मन्त्रणा अद्यैव नियता अस्ति। केन्द्रीय पत्तन पोत परिवहन जलमार्ग मंत्री सर्बानंद सोनोवालः उभे अपि विधेयके प्रस्तुयात्। तत्रैव संसदः प्रावृट् सत्रस्य द्वितीये दिवसे अर्थात् गतदिने अपि सदने जातस्य कोलाहलस्य कारणेन लोकसभायाः कार्याचरणम् अनुदिनं स्थगितं जातम्। लोकसभायां यत्र विपक्षेण बिहार राज्ये मतदातृसूची प्रकरणम् उत्थापितं तत्रैव ऑपरेशन सिन्दूर पहलगाम आतङ्क्याक्रमणादि विषयानाश्रित्य अपि विपक्षिदलेन सततं कोलाहलः कृतः, येन लोकसभायाः कार्यजातं प्रथमम् अपराह्ने द्विवादनं यावत् ततः च अनुदिनं यावत् स्थगितं जातम्। तावत् विपक्षेण कृतं भृशं कोलाहलम् अवलोक्य राज्यसभायाः अपि कार्याचरणं सम्पूर्णदिनाय स्थगितं जातम्। यदा 11 वादने उच्चसदनस्य कार्याचरणं शुभारम्भितं तदा एव विपक्षिदलैः कोलाहलः समारब्धः, येन हि सदनकार्यजातं 12 वादनं यावत् तदनु 2 वादनं यावत् तदनन्तरं च सम्पूर्णदिवसाय स्थगितं जातम्।
अद्य अर्थात् जुलै मासस्य 23 दिनाङ्कः अस्ति। अथ एतद्दिनं भारते राष्ट्रियप्रसारणदिवसत्वेन परिपाल्यते। एतस्मिन्नेव दिवसे गतशताब्दस्य 27 दिनाङ्के देशे प्रथमं तावत् रेडियो इत्येतस्य प्रसारणं प्रशासनेतरसमवायस्य इण्डियन् ब्राड्कास्टिङ्ग् कम्पनी इत्येतस्य बाम्बे स्टेशन् इत्येतस्मात् स्थलात् समारब्धम् आसीत्। दिनमिदं भारते रेडियो इत्येतस्य प्रसारणस्य समारम्भप्रतीकत्वेन प्रसिद्धमस्ति। तावत् ऑल इंडिया रेडियो इति आकाशवाणी या हि खलु प्रथमं भारतीयराज्यप्रसारणसेवात्वेन प्रसिद्धा आसीत्, गतशताब्दस्य 36तमे वर्षे अस्तित्वं सम्प्राप्ता। बांग्लादेशे सोमवासरे जातायाः विमानदुर्घटनायाः अनन्तरं प्रतिवेशिदेशेन भारतेन सहयोगभावः तत्र प्रदर्शितः अस्ति। सहायतार्थं तत्परं भारतं व्रणितानाम् उपचारार्थं चिकित्सकदलानि, परिचारिकाः अथ नैकाः साहाय्यसामग्र्यः तत्र सम्प्रेषितवत्। इतः पूर्वं प्रधानमन्त्री नरेन्द्र मोदी जातायां दुर्घटनायां शोकं प्रकटयन् सर्वविधसहायतायै आश्वासनमपि प्रदत्तवान् आसीत्। तदनु विदेशमन्त्रालयः संसूचितवान् यत् भारतं व्रणितेभ्यः जनेभ्यः जीवनप्रदानाय साहाय्यं करिष्यति इति। संसदीय कार्यमन्त्री किरेन् रिजिजू इत्येषः संसदि विपक्षिदलानां क्रोधावेशम् अवलोक्य विपक्षिदलेषु वाक्प्रहारं कृतवान्। असौ अभिव्यक्तवान् यत् प्रशासनं प्रति प्रकरणं चर्चार्थं तत्परमस्ति, परं प्रतिपक्षजनाः प्रतिकूलाचरणं समाचरन्ति। रिजिजू इत्यसौ अवदत् यत् विपक्षिदलानि संसदि चर्चाक्रमे केवलं कोलाहलं कुर्वन्ति, यस्तु जनहितस्य विविधेषु विषयेषु सदने स्वीकारात्मिकी चर्चा भवेत् इति। हम चर्चा के लिए तैयार हैं, फिर यह सदन चलने नहीं देते हैं। यह डबल स्टैंडर्ड बिल्कुल गलत बात है। चर्चा चाहते हैं तो यह हंगामा मत करो। सरकार ने बार बार कहा है कि हम चर्चा करना चाहते हैं, फिर यह हंगामा क्यों कर रहे हैं? कौन जिम्मेदार लेगा? देश का करोड़ों टैक्स मनी को आप लोग हंगामा करके बर्बाद कर रहे हैं, जवाब देना पड़ेगा। हम लोग सुबह से तैयार करके आते हैं, बिजनेस लेके आते हैं, चर्चा के लिए हम लोग तैयार हैं। आप लोग सदन का समय बर्बाद कर रहे हैं। ये सब हमारा जो कांग्रेस पार्टी और उनके कुछ साथियों ने जो 2 दिन से जो हंगामा कर रहे हैं, मैं इसका खंडन करना चाहता हूँ। प्रधानमन्त्री नरेन्द्र मोदी अद्य ब्रिटेन देशं प्रति गच्छति। प्रधानमन्त्रिणः एतस्मिन् यात्राविषये विदेशसचिवः विक्रम मिस्त्री इत्येषः सूचितवान्। असौ उक्तवान् यत् स्वीये ब्रिटेन यात्रावधौ प्रधानमन्त्री नरेन्द्र मोदी ब्रिटेन देशस्य प्रधानमन्त्रिणा कीर् स्टार्मर् इत्येतेन अथ किङ्ग् चार्ल्स् तृतीय इत्येतेन समं संवादं करिष्यति। विदेशसचिवः एतदपि सूचितवान् यत् अनेक ब्रिटेन देशस्य विश्वविद्यालयाः भारते स्वीयं परिसरम् उद्घाटयितुं समुत्सुकाः सन्ति। सहैव भारत ब्रिटेन देशाभ्यां मिथः सैन्यसंस्थानेषु पूर्वमेव प्रशिक्षकाः अपि नियुक्ताः सन्ति। The Prime Minister will be embarking on an official visit to the United Kingdom tomorrow, the 23rd of July, for discussions during the visit with the Right Honourable Sir Keir Starmer, the Prime Minister of the United Kingdom. And during the visit, he will also call on His Majesty King Charles III. There is also during the visit interaction that is planned with business leaders both from India and the United Kingdom. This will be Prime Minister's 4th visit to the United Kingdom since assuming office. He has visited previously in 2015 and 2018, and he was there in 2021 for the COP26 summit in Glasgow. तावत् विदेशसचिवः विक्रम मिस्त्री इत्येषः इतोपि कथितवान् यत् भारत ब्रिटेन देशयोः मध्ये विज्ञान नवाचार प्रौद्योगिकी क्षेत्राणि द्विपक्षीय सम्बन्धानां प्रमुखस्तम्भत्वेन विकसितानि सन्ति। भारतं ब्रिटेन देशे वैदेशिक निवेशस्य बृहत्तम स्रोतत्वेन अस्ति, येन च अत्र देशे भूयोऽपि लक्षाधिकजनाः आजीविकावसरं प्राप्तवन्तः। एतदतिरिच्य रक्षाक्षेत्रमुद्दिश्य उभयोः देशयोः मध्ये नियमितः संवादः भवति। विदेशसचिवः उक्तवान् यत् ब्रिटेन देशे निवसन् भारतीयः समुदायः ब्रिटेन देशेन समं भारतीय सम्बन्धानां सुदृढः
आधारः अस्ति। Recently opened a campus in Gurugram just last week, actually, and this is the first foreign university to open a campus in India under the new education policy. Just for your information, there are several other UK universities, apart from universities in other countries, several other UK universities that are also considering opening campuses in India under the same policy. The UK is also the 6th largest investor in India with a cumulative investment of $36 billion. And interestingly, India itself is a large source of foreign direct investment in the UK with a cumulative investment of close to $20 billion. There are close to 1,000 Indian companies in the UK that provide employment to nearly 100,000 people. तत्रैव विदेशसचिवः विक्रम मिस्त्री इत्येषः एतदपि सूचितवान् यत् प्रधानमन्त्री नरेन्द्रमोदी जुलै मासस्य 25 दिनाङ्कतः 26 दिनाङ्कं यावत् मालदीव देशस्य यात्रायां भविष्यति। अत्रान्तरे प्रधानमन्त्री नरेन्द्रमोदी मालदीव देशस्य स्वतन्त्रतायाः 60तमे वर्षपूर्त्यवसरे मुख्यातिथित्वेन सहभागितां तत्र समाचरिष्यति। प्रधानमन्त्रिणः मालदीव देशस्य एषा तृतीया यात्रा भविष्यति। विदेशसचिवः प्रकाशितवान् यत् भारतदेशः मालदीव देशस्य प्रमुखः वाणिज्यक्षेत्रीयः सहभागी देशः अस्ति। विकाससहभागितायाः अन्तर्गतं भारतं मार्गं समेत्य अन्यासु अपि आधारभूतसंरचना सम्बद्धासु अनेकासु परियोजनासु कार्यं करोति। देशद्वयस्य मध्ये मुक्तवाणिज्यसन्धिमालक्ष्य आर्थिकस्तरे संवादः जायमानः अस्ति। प्रधानमन्त्रिणः एतस्मिन् मालदीव देशस्य यात्रावधौ कतिपय परियोजनानाम् उद्घाटनम् अथ नवीनानां परियोजनानां घोषणा अपि भविष्यति। केन्द्रप्रशासनं सहकारी क्षेत्रे विश्वस्य बृहत्तमायै खाद्यान्नभण्डारणयोजनायै स्वीकृतिं प्रदत्तवत्। एषा योजना सम्प्रति प्रायोगिकपरियोजनात्वेन क्रियान्विता सञ्जाता। अस्याः परियोजनायाः प्रयोजनं देशे सहकार्यान्दोलनस्य प्रबलीकरणम् अथ ग्रामीणस्तरे भण्डारणस्य कृषिप्रसंस्करणसुविधानां विस्तारमिति अस्ति। एतां सूचनां केन्द्रीयसहकारिता मन्त्री अमितशाहः लोकसभायां लिखितोत्तरस्य माध्यमेन प्रदत्तवान्। असौ कथितवान् यत् अस्याः योजनायाः अन्तर्गतं प्राथमिककृषिसमितीनां माध्यमेन भण्डारणानाम् उपभोक्तृनियुक्तिप्रसंस्करणविभागानाम् अथ उचितमूल्यानां विपण्यः स्थापिताः भविष्यन्ति। अद्य श्रावणमासस्य पवित्रं शिवरात्रिदिनम् अस्ति। एतद्दिनम् उपलक्ष्य शिवालयाः तत्र सज्जिताः सन्ति। बम बम भोले हर हर महादेव इत्योद्घोषैः मन्दिराणि गुञ्जायमानानि सन्ति। निजयात्रायाः अन्तिमक्रमे श्रद्धालवः अद्य गङ्गाजलं सम्प्राप्य भगवतः शिवस्य जलाभिषेकं सश्रद्धं कुर्वन्तः सन्ति। क्रीडावार्तायाम् इंग्लैंड देशे अनुवर्तमानस्य T20 इत्येतस्य क्रिकेट द्वन्द्वस्य अनन्तरं भारतीय महिला क्रिकेट दलस्य एकदिवसीय क्रिकेट क्रीडा शृङ्खलायामपि जयः नियतः। तृतीये द्वन्द्वे 13 धावनाङ्कैः जयः समर्जितः। तावत् हरमनप्रीत इत्येतया शतकीया पालिः खेलिता। एतद्धि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् शुभं भूयात्।